स्यात्प्रासादो वैजयन्तो जयन्तः पाकशासनिः ऐरावतो भ्रमातङ्गैरावणाभ्रमुवल्लभाः ह्लादिनी वज्रमस्त्री स्यात् कुलिशम्भितुरं पविः शतकोटिस्वरुशम्भो दम्भोलिरशनिर्द्वयोः व्योमयानं विमानोऽस्त्री नारदाद्याः सुरऋषयः स्यात् सुधर्मा देवसभा पीयूषममृतं सुधा मन्दाकिनी वियद्गङ्गा स्वर्णदी सुरदीर्घिका मेरुः सुमेरुर्हेमाद्री रत्नसानुः सुरालयः पञ्चैते देवतरवो मन्दारः पारिजातकः सन्तानः कल्पवृक्षश्च पुंसि वा हरिचन्दनम् सनत्कुमारो वैधात्रस्वर्वैद्यावश्विनीसुतौ नासत्यावश्विनौ दस्रौ आश्विनेयौ च तावुभौ स्त्रियां बहुष्वप्सरसः स्वर्वेश्या ऊर्वशीमुखाः घृताची मेनकारम्भा उर्वशी च तिलोत्तमा सुकेशी मञ्जुघोषाद्याः कथ्यन्ते सरसो बुधैः हा हा हूश्चैव माद्या गन्धर्वास्त्रिदिवौकसाम् अग्निर्वैश्वानरो वह्निर्वीतिहोत्रो धनञ्जयः कृपीटयो निर्ज्वलनो जातवेदास्तनूनपात् बर्हिर्षुष्मा कृष्णवर्त्मा शुचिष्केश उषद्बुधः आश्रयाशो बृहद्भानुः कृशानुः पावको नलः रोहिताश्वो वायुसखः शिखावाना शुशुक्षणिः हिरण्यरेता हुतभुक् दहनो हव्यवाहनः।